हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरस्य प्रथमानने उत्तमोत्तम काव्य प्रकरणे पंडितराजेन निशेषच्युतचन्दनम् इति श्लोकस्य अप्पय दीक्षित कृतं व्याख्यानं समालोच्यते। अप्पय दीक्षितेन उक्तं यत् स्तनतटस्य उपरि एव चन्दनच्युतिः अस्ति, अतः एषा चन्दनच्युतिः संभोगमात्रेण साध्या अस्ति। एवं दूरमेव उपरि भागे एव नयनयोः कज्जलस्य अभावः अस्ति। एषोऽपि अभावः संभोगमात्रेण साध्यः। एवं अधरोष्ठे एव रागस्य निर्मृष्टता वर्तते, क्रोञ्छनं वर्तते, तत् एतदपि संभोगेनैव साध्यम् अस्ति। एवं नायिकायाः कृशे शरीरे यः पुलकः रोमाञ्चः वर्तते सोऽपि संभोगेनैव साध्यः। एवं एते चन्दनच्यवनादयः ये चत्वारः अवान्तरवाक्यार्थाः सन्ति, ते असाधारणाः व्यञ्जकाः सन्ति। संभोगं प्रति असाधारण व्यञ्जकत्वं येषु वर्तते। एवं अत्र व्यञ्जकानाम् असाधारण्यम् अप्पय दीक्षितेन उक्तम्। पंडितराजेन उक्तम् अत्र साधारण्यम् एव भवितुम् अर्हति। काव्यप्रकाशकारादीनामपि मतं वर्तते यत् व्यञ्जकं तदेव भवति यत् साधारणं भवति। असाधारण्यं तु व्याप्तिः अस्ति। तर्हि संभोगस्य अनुमेयता स्यात्। किंच तदन्तिक गमन विशिष्टम रमणम अर्थात संभोगः व्यंग्यार्थः वर्तते। तत्र तदन्तिक गमन रूपस्य व्यंग्यार्थांशस्य लक्षणा वेद्यता भवेत्। लक्ष्यता स्यात् न तु व्यंग्यता।
रमण रूपः संभोग रूपः यः अंशः सोपि अर्थापत्ति प्रमाण विद्यः भवति। अर्थापत्ति प्रमाणेनैव रमण रूपः अपि व्यङ्ग्यांशः लब्धः। अतः तत्र शब्द व्यापारस्य व्यञ्जनाया विषयता न संभवति, शब्द प्रमाण गोचरता तत्र नास्ति। अर्थापत्ति वेद्यतायाः एव स्फुटं वचनात्। अन्येन प्रमाणेन यः लभ्यः भवति अर्थः सोऽर्थः शब्द प्रमाणस्य विषयः न स्वीक्रियते। प्रमाणता तत्रैव भवति येन प्रमाणान्तरेण अज्ञातः अर्थः बोध्यते। अन्यलभ्यस्य च शब्दार्थतायाः अस्वीकृतेः एतावत् यावत् पूर्वं विचारः जातः। अद्य इदं विचार्यते। तत्र प्रथमः विचारः अस्ति, यदि केनापि प्रमाणेन रमण रूपस्य अंशस्य व्यङ्ग्यता स्वीक्रियते तदापि निशेषच्युतचन्दनम् इति ध्वनेः उदाहरणं न संभवति। अपितु गुणीभूत व्यङ्ग्यतायाः अत्र प्राप्ति स्यात्, गुणीभूत व्यङ्ग्यस्य उदाहरणं स्यात्। कदा? यदा व्यञ्जकानाम् असाधारण्यं मन्यते। रमण रूपः संभोग रूपः यः वर्तते व्यङ्ग्यार्थः, यद्यपि स व्यङ्ग्यार्थः नास्ति, तत्र व्यङ्ग्यता नास्ति, अर्थापत्ति वेद्यता एव वर्तते। तथापि अर्थापत्ति प्रमाणस्य न्यायादौ पृथक्तया अस्वीकारेण अथवा तुष्यतु दुर्जनः इति न्यायेन रमण रूपः अंशः यः वर्तते तत्र व्यङ्ग्यता यदि स्वीक्रियते तदापि इदं पद्यं ध्वनेः उदाहरणं भवितुं नार्हति, गुणीभूत व्यङ्ग्यस्य उदाहरणं स्यात्। गुणीभूत व्यङ्ग्यस्य मुख्यतया सामान्येन अष्टौ भेदाः सन्ति। तत्र अन्यतमः भेदः वर्तते वाच्य सिद्ध्यङ्ग व्यङ्ग्यम्। यद् व्यङ्ग्यं वाच्यार्थस्य साधकं भवति, यद् व्यङ्ग्यं विना वाच्यार्थस्य सिद्धिः उपपत्तिः न संभवति, तद् व्यङ्ग्यं वाच्यार्थ साधकत्वेन वाच्यं प्रति अंगतां प्राप्नोति। वाच्यं प्रति तत् अंगं भवति व्यङ्ग्यम्। यद् व्यङ्ग्यं वाच्यं साधयति। चन्दनच्युतिरूपः यः वाच्यार्थः वर्तते स न सिद्ध्यति यावत् स
संभोग रूपस्य अर्थस्य प्रतीतिः न भवति। स्तन तटे एव कथम चंदनच्युतिः स्नानेन तु न संभवति। अतः संभोग मात्रेणैव साध्यता चंदनच्यवनादौ वर्तते। अतः इदं पद्यं गुणीभूत व्यंग्यस्य उदाहरणं स्यात्। काव्य प्रकाश कृता ध्वनेः उदाहरणत्वेन इदं पद्यं प्रस्तुतं। भवतापि अप्पय दीक्षितेन निशेषच्युत चंदनम इति पद्यं ध्वनेः एव उदाहरणत्वेन चित्रमीमांसायां प्रस्तुतम्। अतः ध्वनित्वोदाहरणत्वम् अत्र न स्यात्। यदि तटादि घटितानाम् अवान्तरवाक्यार्थानां चंदनच्यवनादीनाम् असाधारण्यं स्वीक्रियते। संभोगमात्रैक साध्यत्वात् असाधारण्यं यदि स्वीक्रियते तर्हि व्यंग्यं रमण रूपं व्यंग्यं संभोग रूपं व्यंग्यं वाच्य साधकत्वेन वाच्यं प्रति अंगम स्यात्। यत्र तु वाच्यमेव अंगम भवति व्यंग्यम अंगी भवति तत्रैव तु ध्वनि व्यवहारः आलंकारिकैः स्वीकृतः अस्ति। तदिह न स्यात्। इत्थं पंडितराजेन निशेषच्युत चंदनम इति पद्ये अवान्तर वाक्यार्थानां यत् संभोग मात्रैक साध्यत्वेन असाधारण्यम् उक्तं तन्निराकृतम्। तर्हि निशेषच्युत चंदन इत्यत्र अवान्तर वाक्यार्थाः ये सन्ति ते साधारणाः कथं भवितुम् अर्हन्ति येन ध्वनेः उदाहरणता यत्र सिद्ध्येत। अतः पंडितराजेन निशेषच्युत इति श्लोके अवान्तर वाक्यार्थानां स्वव्याख्यानेन साधारण्यम् एव प्रतिपादितम्। तथा व्याख्या पंडितराजेन कृता। यया साधितं यत् स्नानेनापि स्तनतटे एव चन्दनच्युतिः सम्भवति। स्नानेनापि नयनयोः उपरि भागे एव कज्जलराहित्यं सम्भवति। स्नानेनैव अधरमात्रे रागस्य अभावः सम्भवति। स्नानेनैव एतत् प्रत्यक्ष द्युति शरीरे रोमाञ्चः अपि सम्भवति। तथा व्याख्यानं कृतम्। एतदेव मुख्यरूपेण अत्र ग्रंथानुसारेण प्रतिपाद्यते। तत्र पूर्वः ग्रंथः वर्तते अन्यच्च यथा कथंचित् अंगीकुरु वात्र व्यंजना व्यापारम्। त्वम् अप्पय दीक्षितः यथा कथंचित्
यद्यपि व्यंजना व्यापारस्य सिद्धिः भवदुक्तरीत्या निःशेषेति पद्ये न भवति, तथापि येन केनापि प्रकारेण यदि त्वम् इच्छसि तर्हि अंगीकुरु व्यंजना व्यापारम्। रमण रूपांशः संभोग रूपांशः यः वर्तते व्यंग्य शरीरस्य स व्यंजना बोध्यः भवतु। तो यथा कथंचित अंगीकुरु स्वीकुरु वात्र व्यंजना व्यापारम अत्र निःशेषच्युत चंदन इति पद्ये अथवा रमण रूपे अंशे व्यंजना व्यापारम स्वीकुरु, तथापि न तव इष्ट सिद्धि तव इष्टस्य ध्वनित्वस्य सिद्धिः निःशेषच्युत इति पद्ये न भवितुम् अर्हति। तव इष्टं वर्तते अत्र ध्वनित्वं, किन्तु ध्वनित्वस्य सिद्धि न भवति। कथं? तो वाच्यानां निःशेषच्युत चंदनस्तटत्वादीनां वाच्यानि यानि सन्ति निःशेषच्युत चंदनत्वादीनि तटघटितं चंदनच्यवनं नयनयोः उपरि भागे एव प्रांत भागे एव कज्जलराहित्यम् अधर एव रागाभावः एवं नायिका प्रत्यक्ष भूतायां तनौ शरीरे रोमांचश्च। तो एते जे वाच्याः सन्ति वाच्यार्थाः सन्ति तेषां पुनश्च अधमत्वस्य भवता प्रतिपादितं वर्तते यत् अस्मिन् प्रसंगे नायके अधमत्वं दूती संभोगे नैव संभवति। तो अधमत्वं यत् वर्तते तो अधम शब्दस्य अधमत्व रूपः यः वाच्यार्थः एवं चंदनच्यवनादि रूपः यः वाच्यार्थः वर्तते तस्य वाच्यानां निःशेषच्युत चंदनस्तटत्वादीनां अधमत्वस्य च त्वदुक्तरीत्या त्वया या उक्ता वर्तते रीतिः व्यंजकानां तेषां वाच्यानाम् असाधारण्यं वर्तते। संभोगमात्र साध्यानि इमानि वाच्यानि सन्ति। संभोगे नैव साध्या एते वाक्यार्थाः सन्ति। अधमत्वम् अपि संभोगे नैव साध्यम् अस्ति इति त्वदुक्तरीत्या एषां वाच्यानाम् अधमत्वस्य च प्रकारान्तरेण अन्येन प्रकारेण अर्थात् स्नानेन अनुपमत्पद्यमानतया असिद्धतया दूती संभोग मात्र निष्पाद्यत्वेन दूती संभोग मात्रेनैव एते वाच्यार्थाः निष्पाद्याः साध्याः सन्ति। एषु दूती संभोग मात्रेण निष्पाद्यत्वं साध्यत्वं वर्तते। अतः दूती संभोग मात्र निष्पाद्यत्वेन गुणीभूत व्यंग्यत्व प्रसंगात् अस्मिन् काव्ये निःशेषच्युत इत्यत्र गुणीभूत व्यंग्यत्वं स्यात्।
दूती संभोग रूपः यः व्यंग्यः अर्थः तम व्यंग्यार्थम विना तटादि घटित चंदन च्यवनादयः वाच्यार्थाः एवं अधम पदस्य अधमत्व रूपः वाच्यार्थः न सिद्ध्यति। दूती संभोग मात्रेनैव साध्याः इमे सन्ति वाच्यार्थाः। अतः दूती संभोग रूपस्य वाच्यार्थ व्यंग्यार्थस्य चंदनच्यवनादि रूप वाच्यार्थस्य साधकत्वेन वाच्य सिद्ध्यंग नामकं गुणीभूत व्यंग्यम तत्र स्यात्। अतः निशेषच्युत इति पद्यं यत् वर्तते तत्र ध्वनित्वं ध्वनि काव्यत्वं उत्तमोत्तम काव्यत्वं वा न सिद्ध्येत। अत्र तु गुणीभूत व्यंग्य काव्यत्वं स्यात् उत्तम काव्यत्वं स्यात्। किंतु आलंकारिक प्रवरैः एवं च त्वयापि अत्र ध्वनित्वम् एव स्वीकृतं वर्तते। ध्वनित्वं तदैव भवति यदा व्यंग्यस्य प्राधान्यम्। अत्र तु व्यंग्यस्य वाच्य साधकत्वेन वाच्यं प्रति अंगता वर्तते। एवं न तवेष्ट सिद्धिः वाच्यानां निःशेषच्युत चंदनस्तन तटात्वादीनाम् अधमत्वस्य च त्वदुक्तरीत्या प्रकारांतरेण स्नानेन अनुपपद्यमानतया असिद्धतया और दूती संभोग मात्र निष्पाद्यत्वेन गुणीभूत व्यंग्यत्व प्रसंगात्। एवं च तव व्याख्याने उपपत्ति विरोधः अपि स्फुटतरः वर्तते। उपपत्तिः सिद्धि विरोधः ध्वनित्व सिद्धि विरोधः वर्तते। ध्वनित्व साधनस्य या युक्तिः वर्तते तस्य विरोधः अस्ति। पूर्वमेव ग्रंथे प्रतिपादितं यत् अप्पय दीक्षितस्य यद् व्याख्यानं वर्तते तेन व्याख्यानेन चंदनच्यवनादीनाम् असाधारण्यं प्रतिपादितम्। तत् सकलालंकारिक विरुद्धम्। यतो हि व्यंजकाः अर्थाः साधारणाः एव स्वीकृताः। तत्र काव्य प्रकाशकारादीनां मतं प्रदर्शितं पुनः पूर्वम्। उपपत्ति विरोधः अपि प्रतिपादितः। ध्वनित्वस्य सिद्धेः विरोधः यत्र भवति ध्वनित्वं न सिद्ध्यति यदि व्यंजकानाम् असाधारण्यं स्वीक्रियते। यतो हि तदंतिक गमन विशिष्टं रमणं तदंतिक गमन विशिष्टः अथवा तदंतिक गमन जन्यः यः दूती संभोगः वर्तते स एव व्यंग्यार्थः अस्ति। तस्य व्यंग्यार्थस्य तदंतिक गमन रूपः यः अंशः स तु त्वदुक्तरीत्या लक्ष्यः भवति लक्षणावेद्यः भवति। रमण रूपः यः अंशः संभोग रूपः यः अंशः वर्तते स तु अर्थापत्ति प्रमाणस्य विषयः भवति। यतो हि भवता उक्तम् अस्मिन् प्रसंगे नायके अधमत्वं यत उच्यते त अधमत्वं तत्र नायके दूती संभोग मात्रेनैव जन्यम् अस्ति।
अतः व्यंजकानाम असाधारण्यम अत्र यत् भवता प्रतिपादितम तद उचितम नास्ति। यद्यपि तटादि घटिताः चन्दनच्यवनादयः वाच्यार्थाः सन्ति, तथापि तेषां सिद्धिः स्नानेनापि भवितुम् अर्हति, स्नानजन्यतापि तत्र भवितुम् अर्हति। कथं साधारण्यं कथं भवति, स्नानजन्यतापि संभोगजन्यतापि तत्र वर्तते इति प्रतिपादयितुं पंडितावृत्त्या प्रतिपादयन्ति, न तु लक्षणया नापि अनुमानादि प्रमाणेन प्रतिपादयन्ति। विदग्धा पुरुषाः स्वकीयम् अभिप्रायं तादृशैः वचनैः तादृशैः अर्थैः प्रतिपादयन्ति यस्य अर्थस्य संबंधः स्वतात्पर्य भिन्नेनापि अर्थेन भवति। अत्र नायिकायाः निगूढ़ं तात्पर्यं वर्तते, सा वस्तुतः वक्तुम् इच्छति यत् त्वं रन्तुं तस्य समीपं गता, किन्तु तथा वाक्यार्थान् सा प्रयुङ्क्ते यैः वाक्यार्थैः स्नाने यैः वाक्यार्थैः स्नानमपि तटादि घटितानां साधारण्यम् एव, साधारणता एव उचितम् अस्ति। केषां तो अति वाक्यानि सन्ति कि तव स्तनतटं चन्दन च्युत निशेषच्युत चन्दनं वर्तते, नेत्रे दूरम अनंजने स्तः, अधरः निर्मृष्टरागः, तव इयं तनुः पुलकिता इति यानि चत्वारि वाक्यानि सन्ति, तेषां वाक्यार्थानां साधारण्यम् एव, वाच्यार्थ साधारण्यम्, अर्थात वाच्यार्थेनापि येषां सम्बन्धः वर्तते, व्यङ्ग्यार्थेनापि वर्तते येषां वाक्यार्थानां। कथं तर्हि स्वयं व्याख्याति निशेषच्युत इति पदस्य एवं अर्थः कर्तव्यः। बन्धुजनस्य न ज्ञातः पीडायाः आगमः प्राप्तिः यया तत्संबुद्धौ कि हे दूति अहं तव बान्धवजनः अस्मि, बान्धवः अस्मि, अतः त्वयि स्नेह विरहजन्या पीड़ा कीदृशी भवति, तो मयि तव बान्धवजनस्य मम कीदृशी पीड़ा वर्तते इति त्वया न ज्ञातम्। अतः हे बान्धवजनस्य अज्ञात पीड़ागमे न गमा तत्संबुद्धौ, हे अज्ञात पीड़ागमे, अर्थात हे स्वार्थपरायणे, यह बन्धुजनस्य पीड़ां व्यथां नानुभवति, स्वकीयम् एव अर्थं साधयति, स स्वार्थपरायणः। अतः हे दूति त्वं स्वार्थपरायणा असि, स्वकीयम् एव कार्यं पश्यसि। अहं त्वाम् उक्तवती
यत मम नायकस्य समीपम गच्छ किंतु त्वं तत्र न गतवती। तो हे वाच्य दशायां व्याख्यानं क्रियते कि वाच्यार्थः यत्र कः वर्तते। तो हे स्वार्थपरायणे स्नानकालातिक्रमवशेन अहं त्वाम् उक्तवती मम नायकस्य समीपं गच्छ किंतु त्वं तत्र न गतवती यतो हि तव स्नान कार्यम् आसीत्। स्नान कालस्य अतिक्रमः भवति, अतः स्नान कालस्य अतिक्रमः न भवतु। अतः त्वं स्नानाय न नदीं गतवती न मम प्रियस्य अन्तिकं त्वं गतवती अपितु मम समीपात् वापिं स्नातुं त्वं गता। प्रतिदिनं तु स्नानाय त्वं नदीं गच्छसि, किन्तु अद्य मन्ये स्नानकालस्य अतिक्रमः भवेत् न भवेत्, स्नानं समये एव भवेत्। एतदर्थं न त्वं मम कार्यं कृतवती न मम प्रियस्य समीपं गतवती नापि नदीं स्नातुं गतवती अथवा वापी या समीपे वर्तते तस्यामेव त्वं स्नानं कृतवती। तो अयि बान्धव जनस्य अज्ञात पीडागमे स्वार्थपरायणे स्नानकालातिक्रम भयवशेन स्नानकालः यः वर्तते स्नानस्य भोजनस्य समयः द्वितीयः निश्चितः स्यात् कि अस्मिन्नेव समये स्नानं कर्तव्यम् अस्मिन्नेव समये भोजनं कर्तव्यम्। तर्हि स्नानकालस्य अतिक्रमणं स्यात् उल्लङ्घनं स्यात् तस्य भवे तस्मात् भयवशेन नदी मदीय प्रिययो नदी जा वर्तते एवं मदीयः जः प्रियः वर्तते प्रियतमः नायकः तस्य नद्याः मत्प्रियस्य च अन्तिकं समीपम् अगत्वा एव न गत्वा एव वापिं स्नातुं त्वं गता। कस्मात् इतः इतः इति पदं तस्मिन् पद्ये वर्तते। इतः अस्मात् कस्मात् मम अन्तिकात्। तो इतः ममान्तिकात् मम समीपात् त्वं गता असि न पुनः तस्य अन्तिकं त्वं न गता। कस्य तस्य तो अधमस्य। यह मदीयः नायकः अधमः वर्तते। अधमत्वस्य कारणं वर्तते यत् मादृशीं सतीं साध्वीम् असौ तिरस्करोति उपेक्षते विरहेण दुःखाकरोति स दुःखदाता वर्तते। उपेक्षां कृत्वा मां दुःखिनीं करोति अतः दुःखदाता स अस्ति। स परस्य वेदनां न जानाति अन्यस्य व्यथां न जानाति अतएव तु माम् उपेक्षते। अहं तु इदानीं तस्य पराजाता अन्याजाता अहं तं प्राप्तुं अतीव विह्वला अस्मि। वेदनाम् अनुभवामि किन्तु स वेदनां न जानाति। तो तस्य
परवेदनानभिज्ञतया, परस्य वेदनायाः व्यथायाः अनभिज्ञतया, अज्ञात्रितया, दुःखदातृत्वेन यः अधमः वर्तते तस्य अधमस्य अन्तिकं त्वं न गता। मदीयः नायकः अधमः अस्ति यतो हि स परस्य वेदनां न जानाति, परवेदनानभिज्ञः वर्तते। अतः परवेदनायाः अनभिज्ञस्य दुःखदा दातुः अधमस्य मम नायकस्य समीपं त्वं न गता। एवं अधमत्वस्य अत्र कारणं वर्तते दुःखदातृत्वं, परवेदनानभिज्ञत्वं, परवेदनानभिज्ञत्व प्रयोज्यं दुःखदातृत्वं, तेन दुःखदातृत्वेन अधमत्वं तत्र अस्ति। तस्य अन्तिकं त्वं न गता, वापिमेव स्नातुं गता। तर्हि स्नानाय गता, वापिमेव त्वं गता, तत्र प्रमाणं किं वर्तते? स्नानचिह्नानि कानि सन्ति तदेव प्रतिपाद्यते। यतः यस्मात् कारणात् निशेषच्युतचन्दनं स्तनयोः तटमेव वर्तते। तव स्तनयोः तटं यत् वर्तते, उपरि भागः यः स्तनयोः अस्ति, तत्रैव चन्दनस्य निःशेषं च्यवनं वर्तते। निःशेषं च्युतं चन्दनं यस्मात् एतादृशं तव स्तनयोः तटम् उपरि भागः वर्तते। न उरस्थलं संपूर्णं वक्षस्थलं, संपूर्णौ स्तनौ निःशेषच्युतचन्दनौ न स्तः। तो न समग्र संपूर्णं उरस्थलं निःशेषच्युतचन्दनम् अस्ति, अपितु स्तनयोः तटमेव तथा वर्तते। कथं मन्ये त्वं वापिं स्नातुं गता? वाप्याम् अनेके युवानः अपि तरुणाः स्नातुम् आगच्छन्ति। अतः यूनां समीपे स्नाने तव लज्जा जाता, अतः त्वं किं कृतवती? स्वकीयौ हस्तौ स्वस्तिकाकारेण निर्मितवती। एवं स्वस्तिकाकारेण हस्तौ कृत्वा करतले स्वस्कन्धयोः न्यस्तवती। पुनः या कफोनिः वर्तते तया स्तनयोः उपरि भागः एव स्पर्शः जातः, अतः उपरि भागे एव चन्दनच्यवनम् अस्ति। तो वापी गत बहुल युवजन त्रपा पारवस्यात्, वापिं गताः ये बहुलाः युवजनाः सन्ति, तरुणाः सन्ति, तेभ्यः या त्रपा जाता लज्जा, अतः त्रपायाः पारवस्यात् लज्जायाः पारतन्त्र्यात् वापि गतान् बहुलान् युवजनान् दृष्ट्वा त्वं लज्जिता जाता। अतः लज्जायाः पारतन्त्र्यात् लज्जा परतन्त्रा तुम जाता, अतः
अंशद्वय लग्नाग्र स्वस्तिकी कृत भुजलता जुगलेन। अंशद्वये, अंशः उच्यते स्कंधः, तो अंशयोः स्कंधयोः वाम दक्षिणयोः स्कंधयोः द्वये लग्ने अग्रे अग्रभागौ ययोः ते भुजलते। लता सदृशौ तौ भुजौ लतावत् कोमलौ कृशौ तौ भुजौ स्तः अतः भुजलते। भुजलते कीदृशे, तो अंशद्वय लग्नाग्रे स्कंधद्वये लग्ने स्तः संबद्धे स्तः स्थापिते स्तः अग्रे मने अग्रभागौ ययोः तादृशे ये भुजलते स्तः। पुनः कीदृशे भुजलते, तो स्वस्तिकी कृते स्वस्तिकाकार रूपेण कृते ये भुजलते स्तः तयोः भुजलतयोः युगलेन द्वन्द्वेन तटस्य एव स्तनतटस्यैव उन्नततया, स्तनतटं हि उन्नतं तव वर्तते, तो स्तनतटस्य तटस्यैव उन्नततया मुहुः आमर्षात्। मुहुः तादृशेन भुजलता युगलेन आमर्षात् संयोगात् स्पर्शात् स्तनयोः तटम् एव निःशेषच्युतचन्दनम् अस्ति। वापी गत बहुल जुवजन त्रपा पारवस्यात् अंशद्वय लग्नाग्र स्वस्तिकी कृत भुजलता युगलेन तटस्यैव उन्नततया उच्चतया मुहुः आमर्षात्। एतादृशेन भुजलता युगलेन उन्नतं यत् वर्तते स्तनतटं तत्रैव स्पर्शः जातः, अतः तटभागे एव चन्दनच्युतिः अस्ति। एवं च त्वयि त्वरायासीत्, यतो हि युवजनाः तत्र आसन्, शीघ्रता आसीत् कि शीघ्रं स्नात्वा अहं गमिष्यामि। अतः त्वया स्वकीयः उत्तरोष्ठः यः वर्तते स सम्यक् न क्षालितः, जले न प्रक्षालितः, किन्तु उत्तरोष्ठापेक्षया यः अधरोष्ठः वर्तते तत्रैव ताम्बूलजन्यः रागः निर्मृष्टः निशेषेण मृष्टः। यतो हि त्वं तत्र गण्डूषं कृतवती, गण्डूषं कृतवती। गण्डूष शब्दः भाषायां हुल्ला इति उच्यते जलेन। गण्डूषं तत्र कृतवती, गण्डूषाय यत् जलं गृहीतं तेन जलेन। एवं च त्वम् अंगुल्या स्वदन्तान् शोधितवती, दन्तशोधनम् अपि त्वया अंगुल्या कृतम्। अतः गण्डूषजलस्य स्पर्शेन एवं च
दंत शोधनेन अंगुली स्पर्शात् अधरे एव रागः निर्मृष्टः उत्तरोष्ठे तथा अंगुली स्पर्शः न जातः गंडूस जलस्य प्रभावः स्पर्शः तथा न जातः त उत्तरोष्ठः यः वर्तते स तु सरागः एव अस्ति। एवं त्वरया सम्यक अच्छालनेन सम्यक रूपेण अक्षालनेन अप्रक्षालनेन उत्तरोष्ठः न निर्मृष्ट रागः अस्ति। निर्मृष्ट रागः यस्मात् तादृशः तव उत्तरोष्ठः नास्ति। अधरस्तु किंतु अधरः तदपेक्षया तस्य उत्तरोष्ठस्य अपेक्षया गंडूस जल रदन शोधनांगुल्यादीनां गंडूस जलस्य रदन शोधनार्थम अंगुल्यादेश्च दंतधावनादेश्च अधिक सम्मर्दम आवहति। अधिकम सम्मर्दम संघर्षम आवहति धारयति। अधरस्तु तदपेक्षया गंडूस जल रदन शोधनांगुल्यादीनां अधिक सम्मर्दम धारयति आवहति। अतः अधरोष्ठः एव निर्मृष्ट रागः न तु उत्तरोष्ठः। एवं नेत्रद्वयम् अपि त्वया न क्षालितं मुखे किमपि जलं प्रक्षिप्तं स्वल्पं जलम्। अतः जलमात्रस्य संसर्गः नेत्रयोः उपरि भागे एव जातः। अतः उपरि भागे एव अंजनराहित्यं वर्तते, कज्जलस्य अभावः अस्ति। किंच सम्यक अक्षालनेन सम्यक रूपेण अप्रक्षालनेन नेत्रे जलमात्र संसर्गात् नेत्रे जलमात्रस्य संसर्गः जातः, सम्मर्दः न जातः नेत्रयोः। अतः दूरं दूर शब्दस्य अर्थः क्रियते उपरि भागे एव अनंजने स्तः। तत्सम्यक् अक्षालनेन ते नेत्रे तव नयने नयनं नयने अनंजने न अंजनम ययोः ते स्तः। किंच तवय्यं तनुः या वर्तते तव शरीरं वर्तते। तव शरीरं तु प्रकृत्या दुर्बलम् अस्ति और तत्र स्नानं कृतवती तो मन्ये जलम् अतीव शीतलम् आसीत्। अतः शैत्यं त्वयि जातम्। अतः शैत्यवशात् तव तनुः पुलकिता वर्तते। तव शरीरे पुलकाः ये सन्ति, रोमाञ्चाः ये सन्ति, ते शैत्यजन्या सन्ति, शैत्यवशजन्याः सन्ति। उपरि भागे एव अंजनराहित्यं नेत्रयोः सम्यक् अक्षालनजन्यं वर्तते। एवं अधर एव रागस्य निःशेषेण मृष्टता अस्ति। यतो हि तत्र गंडूसजलस्य मुखशोधनार्थं
अंगुल्या अंगुलेः दंतधावन काष्ठस्य च अधिक सम्मर्दः जातः अतः अधरः एव निर्विष्ट रागः वर्तते। और तथा विधेन अंशद्वय संलग्नाग्रेण स्वस्तिकीकृतेन भुजलतायुगलेन स्तनयोः तटम एव उन्नततया स्पृष्टं मुहुः स्पृष्टम् अतः तत्रैव चन्दनच्युतिः जाता। एवं शीतवशात् तानववशाच्च तानवं तनोः भावः तानवम् अत्र तनुशब्दः शरीरस्यापि बोधकः कृशस्यापि बोधकः तत्तनोः कृशस्य भावः तानवम् तनुत्वं कृशत्वं तशीतवशात् तनुत्वाच्च तव तनुः पुलकिता वर्तते। एवं विदग्धा नायिका पूर्वम् अभिधावृत्त्या दूतिं बोधयति यत् त्वं तस्य नायकस्य समीपं न गतवती वापिं स्नातुं गतवती अतएव स्नानचिह्नानि इमानि सन्ति। एवं अवान्तर वाक्यार्थाः ये सन्ति तेषां सम्बन्धः स्नानेनापि अस्ति स्नानजन्यतापि तत्र वर्तते। एवं वाच्यदशायां व्याख्या कर्तव्या कि एष वर्तते अस्य वाच्यार्थः। एतादृश व्याख्याने वाच्यार्थस्य बाधः नास्ति अन्वयः क्वचिदपि न बाधितः तटादि घटितत्वेपि वाच्यार्थः अत्र बाधितः नास्ति। एवं तस्याः विदग्धायाः गूढ़तात्पर्या एव उक्तिः उचिता कि विदग्धा या भवति विदग्धा या पुरुषः भवति विदग्धा नायिका भवति तस्याः वचने विवक्षितं यत् वर्तते तात्पर्यं तात्पर्यार्थः यः भवति स निगूढ़ः भवति। अभिधया बोधने तु तत्र निगूढ़ता न संभवति। तस्याः विदग्धायाः गूढ़तात्पर्या एव गूढ़ं वर्तते तात्पर्यं यस्यां तादृशी एव अत्र उक्तिः उचिता वर्तते। अन्यथा वैदग्ध्य भंगापत्ते यः सरलः पुरुषः भवति स स्फुटतया स्पष्ट रूपेण सर्वं वदति अभिधया वदति। अतएव उक्तं वर्तते आशाधर भट्टेन यत् अभिधां भजन्ति सरलाः सरलाः ये जना भवन्ति अविदग्धाः ये भवन्ति चतुराः न भवन्ति अभिधया कथयन्ति। और लक्षणां चतुरा नराः और व्यंजनां काव्यमर्मज्ञाः कवयः कमनाः जनाः इति। तो विदग्धाः ये सन्ति वस्तुतः काव्यवेत्तारः सन्ति काव्यार्थ भावना परिपक्वान्तःकरणाः ये भवन्ति अतीव चतुराः विदग्धाः न तु सामान्य चतुराः ते व्यंजनया एव वदन्ति। यथा राजनीतौ भवति किमपि साक्षात् न उच्यते व्यंजनया उच्यते नापि अभिधया लक्षणयापि न उच्यते। अतएव राजनीतिज्ञानां वाक्यानि विविधार्थानि भवन्ति। तर्हि उच्यते अन्यथा वैदग्ध्यस्य
भंगस्य आपत्ति स्यात् नायिकायां वैदग्ध्यम न स्यात्। यदि साक्षादेव कथयेत् संभोग मात्रैक साध्यता यदि यत्र भवेत् तदा तु तत्र चातुर्यं किं वर्तते। यथा उच्यते अत्र धूमः अस्ति, तद्धूमः वह्नि विना न संभवति, यतः धूमेन अनुमितः भवति वह्नि। तो वह्नि अत्र स्फुटतया प्रतीयते। विदग्ध परिषत्सु विदग्ध गोष्ठीषु व्यंजनया एव व्यवहारः भवति। इत्थं यदा चन्दनच्यवनादीनां स्नानेनापि सम्बन्धः सिद्धः भवति तदा या दूती वर्तते सा वक्तुं नार्हति यत् त्वं माम् उपालभसे। वाच्यदशायां स ज्ञातवती सा ज्ञातवती कि स्नानेनापि एतत् सम्भवति। तदेव उच्यते एवं साधारणेषु येषु वाक्यार्थेषु मुख्यार्थे बाधाभावात् पुनश्च साधारणः यदा एते वाक्यार्थाः एवं भवन्ति चन्दनच्यवनादयः तदा मुख्यार्थबाधा नास्ति। तो मुख्यार्थबाधस्य अभावात् और तात्पर्यार्थस्य तात्पर्यार्थः यः संभोग रूपः अर्थः विवक्षितः वर्तते नायिकाया। नायिका तु संभोगम् एव प्रकाशयितुम् इच्छति कि त्वं मम नायकेन भुक्ता अथवा त्वया स नायकः भुक्तः। तो उपभोग रूपः यः अस्ति स यः तात्पर्यार्थः तस्य झटिति शीघ्रम् अनाकलनात् अज्ञानात् कुतः अत्र लक्षणावकाशः। अत्र लक्षणायाः कस्मात् कारणात् अवकाशः स्यात् लक्षणापि नास्ति। एवं चन्दनच्यवनादीनां व्यभिचारित्वेन स्नानेनापि जन्यतया संभोगात् व्यभिचरिततया अनुमितेः अपि अवसरः अर्थापत्तेः वा अवसरः अत्र न भवति। एवं अस्य पद्यस्य वाच्यार्थः वर्तते। पुनश्च यदा तात्पर्यं ज्ञायते वक्त्रादीनां कि वक्ता कीदृशः, तो वक्तुः वैशिष्ट्यं प्रकरणस्य वैशिष्ट्यं एवं च बुद्धुः वैशिष्ट्यं ज्ञायते तदा पुनः व्यङ्ग्यार्थः भवति यत् उपभोगजन्यत्वं वर्तते चन्दनच्यवनादिषु इति। तो व्यङ्ग्यार्थः व्यङ्ग्यपक्षे कथं व्याख्यानं वर्तते इति अग्रिमे दिने विचारयिष्यते। इत्थं निशेषच्युते इत्यत्र तटादिघटितानां चन्दनच्यवनादीनां साधारण्यं रसगंगाधरकारेण प्रतिपादितं कि स्नानजन्यत्वम् अपि तत्र संभवति। एवं व्याख्याने सति एवं च संभोगजन्यत्वम् अपि भवति इति व्यङ्ग्यार्थपक्षे व्याख्यानं पुनः विचारयिष्यते। अद्य एतावदेव।